नमः उमामहेश्वराभ्यां नमः सदे पुरन्दराभ्यां नमः माता पितृ नमः इष्टदेवताभ्यो नमः मम वंशकुलदेवताय कुलदेव्यै नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः गंगादे नदीभ्यो नमः सर्वतीर्थेभ्यो नमः द्वादश ज्योतिर्लिंगाय नमः एतत् कर्म प्रधान देवी देवताभ्यो नमः नित्यबुद्धि सहिताय श्रीमन्महागणाधिपतये नमः सुमकस्य करन्दस्य विलोकदिकरणकरालम्बोदरस्य विकटो विजरणाशो विनायकालं मृगेदलकराणरक्षो द्वादशेनानि नामानि यावते शृणुयादपि विद्यानं देवाय च परिवेशे निर्गमे तथा सङ्ग्रामे सङ्कटस्यैव विघ्नस्य विधाय